ओम श्री गुरुभ्यो नमः हरिः ओम ओम प्रते सोतार ओण्यो ओरसम्मदाय कृष्वये सर्गो न तक्त्येतशः कृत्वा दक्षस्य रथ्यमपोवसा नमन्धसा गोषामण्वे एषु सश्चिमा अनप्तमप्सु दुष्टरं सोमं पवित्र आसृजा पुनीहीन्द्राय पातवे प्रपुनानस्य चेतसा सोमः पवित्रे अर्षते कृत्वा सधस्थमासदत प्रत्वा नमोभिरिन्दव इन्द्रसोमा असृक्षता महेभरायकारिणाः पुनानो रूपे अव्यये विश्वा अर्षन्नभिश्रियाः शूरो न गोषु तिष्ठते दिवो न सानुपिप्युषे धारा सुतस्य वेधसाः वृथा अपवित्रे अर्षते त्वं सो ओमविपश्चितन्तना पुनान आयुषो अव्यो वारं विधा आवसे ॐ शान्तिः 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 हरिः ॐ।